सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। भगवान् बुद्धः पूर्वस्मिन् जन्मनि बोधिसत्त्वः आसीत्। सः एकस्मिन् नगरे क्रीडनकानि विक्रीय आजीविकां प्राप्नोति स्म। तस्मिन् नगरे अन्यः अपि क्रीडनकविक्रेता आसीत्। सः स्वभावेन दुष्टः वञ्चकः च आसीत्। सः कदाचित् बोधिसत्त्वम् अवदत्, आवां प्रतिदिनम् अपि एकस्याम् एव वीथ्यां युगपत् वाणिज्यार्थं न चराव, पृथक् पृथक् वीथ्यां चराव, प्रतिदिनं वीथिपरिवर्तनं करवाव इति। बोधिसत्त्वेन एषः समयः स्वीकृतः। तस्य नगरस्य एकस्यां रथ्यायाम् एकं पुरातनं हर्म्यम् आसीत्। तस्मिन् एकं कुटुम्बं निवसति स्म। पूर्वकाले तत् कुटुम्बं धनाढ्यम् आसीत्, किन्तु साम्प्रतं तु धनहीनं तत्। तस्मिन् कुटुम्बे एकया बालया सह वृद्धा काचित् वसति स्म। बाला सदा क्रीडनाय क्रीडनकं पृच्छति स्म। यदा क्रीडनकविक्रेता गृहस्य पुरतः आगतः तदा बाला वृद्धाम् अवदत्, क्रीडनकं दापयतु कृपया इति। वृद्धा गृहात् एकं पुरातनीं स्थालिकाम् आनीय तस्मै क्रीडनकविक्रेत्रे दर्शयित्वा अवदत्, अस्याः स्थालिकायाः विनिमयेन एकं क्रीडनकं यच्छ, येन अहं मम पुत्रिकां प्रसन्नां कुर्याम् इति। स्थालिकां दृष्ट्वा सः क्रीडनकविक्रेता अवदत्, अस्याः स्थालिकायाः विनिमयेन एकं तुच्छं क्रीडनकम् अपि न प्राप्यते, अतः अन्यत् किमपि पात्रं धनं वा यच्छ इति। वृद्धा प्रत्युवाच, अन्यत् किमपि मम गृहे नास्ति इति। सः क्रीडनकविक्रेता ततः अगच्छत्। द्वितीये अहनि तत्र बोधिसत्त्वः क्रीडनकानि विक्रेतुम् आगतवान्। सा वृद्धा तम् अपि आहूतवती, स्थालिकां दर्शितवती च। स्थालिकां दृष्ट्वा बोधिसत्त्वः अवदत्, आर्ये, एषा स्थालिका सुवर्णमयी अस्ति। मम सर्वाणि अपि क्रीडनकानि यदि दीयेरन् तर्हि अपि अस्याः स्थालिकायाः तुल्यता न भवेत् इति। एतत् श्रुत्वा वृद्धा अवदत्, वत्स, स्थालिका सुवर्णमयी न आसीत्। भवतः स्पर्शेन सा सुवर्णमयी जाता स्यात्। भवान् एकं तुच्छं क्रीडनकं यच्छतु, तावता अलम् इति। बोधिसत्त्वः निष्कपटः आसीत्। सः सर्वाणि क्रीडनकानि तस्यै दत्त्वा स्थालिकां स्वीकृतवान्। स्वसमीपे यावत् धनम् आसीत् तत्सर्वम् अपि तस्यै अयच्छत् च। एतस्मात् वृद्धा सम्प्रीता अभवत्। अन्यस्मिन् अहनि सः वञ्चकः विक्रेता तत्र आगत्य, स्थालिका दीयताम्, तस्याः विनिमयरूपेण एकं तुच्छं क्रीडनकं दास्यामि इति अवदत्। तत् श्रुत्वा सा वृद्धा अवदत्, सा स्थालिका तु सुवर्णमयी आसीत्। तस्याः विनिमयेन मया अनेकानि क्रीडनकानि प्राप्तानि इति। वञ्चकः विक्रेता तत् वचनं श्रुत्वा शोकमग्नः अभवत्। सः अपि स्थालिकायाः सुवर्णमयत्वं जानाति स्म, तथापि अतिलोभेन तुच्छं क्रीडनकम् अपि दातुं न सिद्धः आसीत्। भाग्येन आगतं धनं परहस्तगतं ज्ञात्वा सः शोकाकुलः भूत्वा चित्तस्वास्थ्यभ्रंशात् उन्मत्तः अभवत्।